श्रीगुरुभ्यो नमः। हरिः ओम्। गणानां गणपतिमहामहे वेङ्कटेश्वराय ज्येष्ठाय ब्रह्मणां ब्रह्मविश्वाय श्रीमहागणाधिपतये नमः। प्रणोदेवीहस्मदेवादेवीर्वाजनेपदी धीनामनस्त्रयवदेवाय महाहस्मत्यै नमः। श्रीगुरुभ्यो नमः। हरिः ओम्। शिवनामरुभ्यां या देवी सर्वमङ्गलां तया स्मरां दब्धां सर्वलोकमङ्गलं श्रमयज्ञे गन्धत्यागविलोयनगः लम्भोरजविकटाक्षरायोगनादिमा धर्मयेतगणाध्यक्षमालयन्द्रोयाना वक्रण्डो श्रीमेनो हेरम्बस्कन्दपुरमय षोडशनामानि परिणयामि विद्यारम्भेवाहि सङ्गमेन संग्रामेणवकारीशविघ्नसमयायते शुक्लाम्बरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्याये सर्वविघ्नोपशान्तये तदेव लग्नं श्रियं तदेव ताराबलं चित्रबलं तदेव विद्याबलं दैवबलं तदेव लक्ष्मीपदेङ्गिरं स्मरामि यत्र योगीश्वरो कृष्णो यत्र माधवमन्त्रः तत्र श्रीमेवद्रवेण मम सर्वदा महागणाधिपतये नमः। महागणाधिपतये नमः। लक्ष्मीदेवताभ्यो नमः। लक्ष्मीदेवताभ्यो नमः। सरस्वतीदेवताभ्यो नमः। सकलदेवताभ्यो नमः। सकलदेवताभ्यो नमः। अयं मुहूर्तस्तु मुहूर्ताले दुनियादीनां नवानां ग्रहाणां छन्दः अनुकूल्यता फलसिद्धिरस्तु साध्यं विभक्तिसंयुक्ता बहिर्न योजितं कुर्यात् गृहाणमङ्गलं दीपं त्रैलोक्यं निरामः भक्तादीनां प्रयच्छामि राहिमं न चाद्वारा दिव्यज्योतिर नमोऽस्तुते। साध्यं विभक्तिसंयुक्तं बहिर्न योजितं कुर्यात् गृहाणमङ्गलं दीपं त्रैलोक्यं निरामः भक्तादीनां प्रयच्छामि राहिमं न चाद्वारा दिव्यज्योतिर्नमोऽस्तुते। दिव्यज्योतिर्नमोऽस्तुते। साध्यं वहेन योजितं प्रियां गृहाणमङ्गलं दीपं त्रैलोक्यं निरामः भक्तादीनां प्रयच्छामि राहिमं न चाद्वारा दिव्यज्योतिर्नमोऽस्तुते। दिव्यज्योतिर्नमोऽस्तुते। दीपलक्ष्मीदेवताभ्यो नमः। दीपलक्ष्मीदेवताभ्यो नमः। अलङ्कारार्थं अक्षतां समर्पयामि। दीपलक्ष्मीदेवताभ्यो नमः। अलङ्कारार्थं पुष्पां समर्पयामि। दीपलक्ष्मीदेवताभ्यो नमः। अलङ्कारार्थं अक्षतां समर्पयामि। दीपलक्ष्मीदेवताभ्यो नमः। अलङ्कारार्थं पुष्पां समर्पयामि। दीपलक्ष्मीदेवताभ्यो नमः। प्रार्थनापूर्वक नमस्कारं समर्पयामि। दीपलक्ष्मीदेवताभ्यो नमः। षोडशनामपूजां समर्पयामि। दीपलक्ष्मीदेवताभ्यो नमः। षोडशनामपूजां समर्पयामि। आजम्य हस्तोक्षालय आजम्य हस्तोक्षालय आजम्य केशवाय स्वाहा नारायणाय स्वाहा माधवाय स्वाहा गोविन्दाय महाविष्णवे नमः मधुसूदनाय महात्रिविक्रमाय महावामनाय नमः वेदाय महावशीकेशाय महादशाय दामोदराय महानिर्धान कोटि अनिर्धान नामलक्ष्याय महाविष्णुनाय नमः यमाग्नो वेदहरये नमः श्रीकृष्णाय नमः श्रीकृष्णवरब्रह्मणे नमः श्रीकृष्णाय नमः श्रीकृष्णवरब्रह्मणे नमः अक्षन्तु वासुदेवस्य వెనక్కి వేసుకొని సార్ ఉత్తిష్టంతో భూతవిషాయే భూమివారయ ఏదేహేన బ్రహ్మకర్మ సమారభై 3 వేలతో ప్రాణాయామం చేసి కుడివైపు నుంచి గాలి వీచి ఎడమవైపు నుంచి వదిలేస్తున్నాడు. ఓం భవః ఓం శవః ఓం మహాజ్ఞనః ఓం తవః ఓం తస్సవితుర్వరేణ్యం తస్సవితుర్వరేణ్యమహే దేవయం జ్ఞానయాదు వదిలేసైన మమ అనుకోండి. ఓం మమ మాతృకశ్యద్వాసి పరమేశ్వరం దిశ్య పరమేశ్వర తిథ శివే త్రిదైవం శ్రీ మహావిష్ణునాథ్యవరమానశ్యాద్య బ్రహ్మణః विधिवरागर्भे दैवस्तन्मन्त्रे कलियुगे ब्रह्मवादयं वेवेवर्षे भरतन्ने मेरोषे भागे श्रीशैलस्य ईशान्यप्रदेशे कृष्णा गोदावरीं च प्रदेशे विद्याफले विद्यासुनिरोष्मिन् वर्तमानेन व्यवहारिकवस्तुस्य यात्रमानेन श्री पराभवनाम संवत्सरे उत्तरायणे वसन्तऋतु चैत्रमासे शुक्लपक्षे त्रयोदशम्यां वासरा
शुद्धवासे कायमास सुनक्षत्र शुभयोगना शुभकरणा एवं गुणा विशेषनिष्ठां कृतो अश्यां श्रीमणः प्रेपल्लगोत्र भवस्य मम जानकीलक्ष्मीवायनं वेश्य वरुद्रगोत्र भवस्य लक्ष्मीवेङ्कटेश्वरनाम वेश्य कृष्णश्रीनाम वेश्य रासनागोत्र भवस्य चरणनाम वेश्य रासनागोत्र भवस्य श्रीमानाम वेश्य कुवालगोत्र भवस्य नायकनाम वेश्य सर्वस्य आस्यां श्रीमणः परिवारगोत्र भवस्य सुरराजनाम वेश्य हिंदुप्रियानाम वेश्य विश्वनाम वेश्य पूर्विकानाम वेश्य कामागोत्र भवस्य नायकनाम वेश्य कवितानाम वेश्य सायकल्यानाम वेश्य मेस्त्रीनाम वेश्य सर्वस्य अस्यां श्रीमणः पवनगोत्र भवस्य रवींद्रबाबुनाम वेश्य श्रीदेवीनाम वेश्य लास्टिनाम वेश्य लास्टिनाम वेश्य सर्वस्य अस्यां श्रीमणः अनंतागोत्र भवस्य शरत्कालनाम वेश्य झांसीनाम वेश्य चरितनाम वेश्य सर्वस्य सर्वस्य क्षेम मम मातः कुटुंबानां क्षेम स्थैर्य धैर्य वीर्य विजय अभय आयुः आरोग्य ऐश्वर्य अभि वृक्षत्व धर्म अर्थ काम्य मोक्ष चतुर्विध फल पुरुषार्थ सिद्ध्यर्थं मम प्रयाणकाले वाहनमुख्यो जलमुख्यो अकालमुख्यो अघोरमुख्यो इच्छादि नष्टमुख्यो निवारणमस्तु तद्वारा दीर्घायुष्यमस्तु मम गृहेण उद्योगेन व्यापारेण व्यवसायेन अंतःशत्रु बहिर्शत्रु स्नेहशत्रु बन्धुशत्रु सकलशत्रु निवारणमस्तु तद्वारा मम गृहेण लक्ष्मी स्थिरनिवास योग्यता फल सिद्धिरस्तु मम श्री चैतन्य विद्यासंस्थे मयूरी भवन्तु मम नूतन विद्या संवत्सर प्रारंभ समये मम नूतन विद्या संवत्सरे सकल विद्यार्थी विद्यार्थिनः उन्नत विद्या पारंगता योग्यता फल सिद्ध्यर्थं विद्या संबंधित सकल कार्येषु निर्विघ्नेन परिसमाप्ता योग्यता फल सिद्ध्यर्थं सकल विद्यार्थी विद्यार्थिनः आयुः आरोग्य योग्यता फल सिद्ध्यर्थं नूतन विद्या संवत्सर प्रारंभ समये सरस्वती देवी देवता पूजांच प्रारंभ समये विद्या गणपति देवता पूजांच करिष्ये मम धनलक्ष्मी करुणा कटाक्ष फल सिद्धिद्वारे मम श्री चैतन्य विद्या संस्थे मम लक्ष्मी स्थिरनिवास योग्यता फल सिद्ध्यर्थं मम महालक्ष्मी पूजांच समये लक्ष्मी गणपति देवता पूजांच करिष्ये पूजांच करिष्ये कारयिष्ये तदंगा कलिशाराधं करिष्ये अंबकोणकलशम अंबकोणकलशमादाय कलशं गन्धपुष्पाचलंकृत्य कलशमुखे रस्ते गन्धे विश्वनास्थितः मूले पुष्करो ब्रह्मा मध्ये मन्त्रनास्थितः पुष्यवसारसवेत्तद्दीपवसुतः ऋग्वेदो यजुर्वेदो सामवेदो धर्मः अङ्गे शैलासवेदो सामुसमास्थितः आभवायुधं सर्वं विश्वाभूतान्यवः ब्रह्मवावः पशुमा पूर्णमा ब्रह्मणमा स्मराडापादिराडापस्मराडापा चन्द्राविष्य भोजोदीविष्य भोजविष्य भो सत्यमापा समादेवता आपो भूर्भुवस्य वर परम आपन తీసుకొని నీళ్ళలో తిప్పండి గంగే చమనే చేవ కృష్ణ గోదావరి సరస్వతి నర్మదే సింధు కావేరి జలేషు హనేంద్రో ఆయాంతు శ్రీ మహాగణాధిపయార్థం మమ రుక్తశేఖక సర్వతీర్థానావాహ్య కలసోదకేన
पूजा द्रव्यान् संप्रोक्ष्य देवं विपंचनुकोंడి ఆత్మానాంచ సంప్రోక్ష్య నమోబావు తీసుకొని స్వామి వారికి అలా గురుగులాగా పట్టుకోండి అసలు ఇదే పునవసు పునశ్చ ప్రాణమేనో దేహి బహునిత్యం చెప్పేసి నిత్యమోదే మూలే ఆత్మస్తమవై ప్రాణవః నామస్య సాంగంసా ఇదమోముష్టిమత్మిత్రం పరివాహమిదా జం గణపతిలోకమాలకమావహయామి ఓం భూ విద్యాం నమః భవః విద్యాం నమః స్వః లక్ష్మీం నమః భూర్భువః కాళిద్దిగం నమః హరిద్దిగం నమః స్థాపయామి పూయామి గ్లాసులో పెట్టేసుకోండి మహాగణాధిపతయే నమః महागणाधिपतये नमः आलध्यानं विकलाब्धवृन्दन्तिमकं भुजगेन्द्रसर्पगदाभरणं गजनीलगजेन्द्रगणाधिपतिं प्रणतस्मि दिवाकरहस्तिमकं सुरसुरगणपतिसुन्दरकेशं ऋषिगणपतिघ्नसमानं भवय गणपतिपद्मधीरं जय गणपति दिव्यामस्ते गजमतिवक्त्रं गयापुत्रं गणगणमित्रं गणपतिप्रियं करलपदसंख्यं गणवान् कवलितपद्मजं सुरपतिवन्द्यं सुन्दरवक्त्रं सुन्दरमणिमकुटं प्रणतदेहं प्रविडदगां षड्गीर्तालमिदं तत्तच्छड्गीर्तालमिदं महागणाधिपतये ध्यायामि ध्यानोपयामि आवाहयामि नमस्मै स्मरणोपयामि नमोभवतु नीचलं सर पादयो पाद्यमोपयामि हस्तयो अग्निमोपयामि आत्मोपयामि शुद्धास्नानोपयामि स्नानं शुद्धा आचमनोपयामि मत्सुरोपयामि यज्ञोपयामि यज्ञोपयार्थम् अक्षरार्थमोपयामि श्रीगन्धाञ्जधारयामि गन्धधारान्तरयामि नित्युष्टाग्रहे नीश्वरीं सर्वदामं काम्यप्येस्यं महागणाधिपतये नमः परिमल दिव्यश्री यन्नामोपयामि आयनैते परायणे दुर्वारोहणकृष्णे नात्राशपत्रैकाने समुद्रशीघ्रायणे अलङ्करणार्थं मम श्रीचन्द्रनामोपयामि महागणाधिपतये नमः नानाविधपरिमलपत्रवाक्षरपूजां करिष्ये नानाविधपरिमलपत्र पुष्पपूजां करिष्ये ॐ गं गणपतये नमः ओम सुमकाय नमः ओम जयकंदाय नमः ओम कपिलाय नमः ओम गजेन्द्रगाय नमः ओम लंबोदराय नमः ओम विकटाय नमः ओम विघ्नराजाय नमः ओम विनायकाय नमः ओम धूमकेतवे नमः ओम गणाध्यक्षाय नमः ओम बालेन्द्राय नमः ओम गजाननाय नमः ओम वक्रतुण्डाय नमः ओम सुवेमाय नमः ओम हेरम्भाय नमः ओम स्कन्दगौरवयाय नमः ओम सर्वसिद्धिप्रदायकाय नमः गजाननाय गणाध्यक्षाय नमः विघ्नराजाय नमः विनायकाय नमः भयमात्राय नमः भीमकाय नमः प्रमकाय नमः सुमकाय नमः सुप्रैकाय नमः सुकनले नमः स्वाध्यक्षे नमः स्वाग्ने नमः महागणपतये नमः मान्याय नमः कालाय नमः बलाय नमः हेरम्बाय नमः लंबगरणाय नमः स्मृतिराय नमः महादाय नमः महात्याय नमः वीराय नमः मंत्रे नमः मंगलस्वरूपणे नमः प्रणाय नमः प्राज्ञाय नमः विघ्नहर्ते नमः विष्णुवन्ते नमः विराटपदे नमः श्रीवलये नमः शृंगारणे नमः अस्मिवत्यवाय पंचहस्ताय नमः पार्वतीयन्ते नमः प्रभवे नमः कुमारप्रभवे नमः शिवाय नमः पुण्याय नमः प्रमोदाय नमः मोदकप्रियाय नमः कान्तिपदे नमः प्रतिपदे नमः कविलासप्रियाय नमः ब्रह्मचारिणे नमः ब्रह्मविद्याविभवे नमः विष्णवे नमः विष्णुप्रियाय नमः तैविदाय नमः यतन्मदाय नमः ईश्वरकामाय नमः ध्यायने नमः ईश्वरकिन सेविताय नमः गंगासुताय नमः घनाधीशाय नमः गंभीरनाराय नमः नमः अविष्टवाय नमः ज्योतिषे नमः तैलहे नमः भावगम्याय नमः मंगलप्राय नमः वित्ताय नमः प्रभाकराय नमः सत्यधामने नमः सत्याय नमः सत्सामनाय नमः दिव्यांगाय नमः मणिकिंकरमेकाय नमः सहिष्णुवे नमः सदोलिताय नमः विगाढधारिणे नमः विश्वदृश्ये नमः विश्वदर्शापदे नमः कल्याणगुरवे नमः ब्रह्मेन्द्रवेशाय नमः परायणाय नमः नमस्तेगाराय नमः सर्वेश्वराय नमः विघ्नेश्वराय नमः महागणाधिपतये नमः लक्ष्मीदेवताय नमः सकलदेवताभ्यो नमः नानाविधपरिमलपत्रवाक्षपूजां समर्पयामि नानाविधपरिमलपत्रपुष्पपूजां समर्पयामि
समर्पयामि अग्निमिति धूपं धूपमाघ्रापयामि धूपं मनस्पृत्युभवै दिव्यै प्राणागन्धे समीरा आग्रे तव देवानां धूपोऽयं प्रवेदां सकलदेवताभ्यो नमः धूपमाघ्रापयामि धूपं मनस्पृत्युभवै दिव्यै प्राणागन्धे समीरा आग्रे तव देवानां धूपोऽयं प्रवेदां सकलदेवताभ्यो नमः धूपमाघ्रापयामि प्रत्यक्ष्य दीपं दर्शयामि धूपदीपां शुद्धा आचमनीं समर्पयामि नैवेद्यं ओं भूर्भुवः ఈ అర్పకుల పైన నీరు సార్ ఓం భూర్భువః తస్సవిలోరేణ్యం భర్గవదేవశ్రీమహే ధియోయం యోనయాదు సత్యనత్యేన ప్రసిద్ధ్యా అమృతమస్తు స్వామివారికి లైస్తాలు చూపించండి ఓం ప్రాణ ఐశ్వర్య జ్ఞాన ఐశ్వర్య జ్ఞాన ఐశ్వర్య నమః ఐశ్వర్య ब्रह्मणे ईश्वरः मध्यमध्यमान् समर्पयामि हस्तवृक्षामि पादवृक्षामि समर्पयामि ताम्बूलं ताकन् सः भोगे बलेशे पूरेणागवलेहलेका मुक्तादुमायक्तं ताम्बूलं प्रवेदां ताम्बूलं समर्पयामि निराजनं यशस्करं बलवन्तं प्रवृत्तं तमेव राजा प्रभव संकीर्णाय नागाश्वरेण नरां सर्वेभ्यो सर्वेभ्यो नमस्ते अस्तु रुद्ररूपेभ्यः महागणाधिपतये नमः अहं कर्पूरनीराजनश्यामि नीराजनं शुद्धा आचमनप्रेम कलकचुकलः पार्वतीपतये हर हर महादेव हर अहं पुष्पं सुमजच्चैकदन्तच्चाकविलो येनगः सम्भोदजविकलो विघ्नराजगणाधिपा भ्रमयेत गणाध्यक्षामाल इन्द्रोयाम वक्रण्डोषिपेन महेन्द्रस्कन्दगुरुमय षडैरामानि यत्परि समयापि विद्यार्भयमाहे गङ्गमेन्द्र सङ्ग्रामे सर्वकार्येषु विघ्नस्तस्मयायते तत्त्वज्ञात्महे ग्रन्थाय धीमहि तन्नो धन्तित्वजोदयातु विद्यागणदेवताभ्यः नमः आरालयन्त्यो वेदोक्तशोदन्देवी अमृतविष्णुं समर्पयामि इति आत्मप्रवेश नमस्कारं समर्पयामि चित्तयामः सर्वज्ञानपूजनं समर्पयामि धनप्रसादफलैस्तु ज्ञानप्रसादफलैर्दिग्धारयमावश्य मनस्सङ्कल्पिता सकलकार्येषु सकलविघ्नदोषपरिहारिस्तु पल्लवैक्यप्रशंसा यज्ञेन यज्ञमयन्ते देवा तान् धर्मान् प्रमाणसन्ते येन आगमेवान्यते यत्र पूर्वे साच्यन्ते देवः महागणाधिपतये नमः क्षेमाय पुनरागमनाय चरास्थानं समर्पयामि तवलभावदेशं अमोदादिं पूर्वपట్టుకోండి అసలు ఇదే పునః ప్రాణమిహో దేహి భవని ప్రజీపేశ్వరి తిరుమలే మూలయానమస్తే నమః నమః కాండం సాయి గుణాం శ్రీమతే విక్రమ పరివాహనేన సరస్వతి దేవి దేవతామావాహయామి ఓం భూ సరస్వతీమావాహయామి ఓం భువః వాణీమావాహయామి ఓం సుమః పుష్కరుణమావాహయామి స్థాపయామి పూజయామి జాగ్రత్త పెట్టేసుకోండి సరస్వతి దేవి దేవతాభ్యో నమః सरस्वती नमस्तुभ्यं वरदे कामरूपिणी विद्यारम्भे माहे जन्मकमयत कङ्गामेश्वरगानेषु विघ्नस्तस्मयायते सरस्वती देवी देवताभ्यो नमः ध्यायामि ध्यानं समर्पयामि आवाहयामि नवरत्नैः समर्पयामि पौनभावुक्त नीलजलं सर अमोघ पादाल मेरा पादयो आद्यं समर्पयामि आम चेतु में चलने हस्तयो आद्यं समर्पयामि मुखे आद्यं समर्पयामि शुद्धालिक स्नानं समर्पयामि स्नानं शुद्ध आद्यं समर्पयामि वस्त्रं समर्पयामि यज्ञवीरं समर्पयामि श्रीगन्धाजलायामि सरस्वती देवी देवताय नमः नानाविध धर्मपत्रा अक्षतपूजाञ्च करिष्ये नानाविध धर्मपत्रा पुष्पपूजाञ्च करिष्ये सरस्वती देवी देवताभ्यो नमः नानाविध धर्मपत्रा अक्षतपूजाञ्च करिष्ये पुष्पपूजाञ्च करिष्ये ओम सरस्वत्यै नमः ओम महारुद्राय नमः ओम मान्याय नमः महामायाय नमः नमः श्रीप्राय नमः पद्मालयाय नमः पद्माक्षाय नमः पद्मवक्त्राय नमः शिवालयाय नमः पुस्तकहस्ताय नमः ज्ञानमुद्राय नमः रमाय नमः कामरूपाय नमः महाविद्याय नमः पारगनाशिन्याय नमः महाश्रेयाय नमः मालिन्याय नमः भोगाय नमः भूयाय नमः महाभूयाय नमः भागाय नमः महाक्षाय नमः दिव्यांगाय नमः सर्वज्ञाय नमः काल्याय नमः बाधाय नमः कालाय नमः कुशाय नमः सीताय नमः विमलाय नमः विश्वाय नमः विद्युन्मलाय नमः विष्णुवे नमः चन्द्रिकाय नमः चन्द्रलेख विभूषणाय नमः महाबलाय नमः सावित्र्याय नमः सरसाय नमः दिव्याय नमः दिव्यालंकार भूषिते नमः वाग्देव्याय नमः वसुदाय नमः तीव्राय नमः महाभद्राय नमः महाभद्राय नमः महाबलाय नमः महाभद्राय महाबलाय भोगाय नमः भारद्राय नमः भामाय नमः भौमदेव जितलाय नमः विद्यावासिन्याय नमः चण्डिकाय नमः सुभद्राय नमः सुरभूजिताय नमः वैष्णवीय नमः वैष्णवीय नमः ब्राह्मणे नमः ब्रह्मज्ञानाय नमः साधनाय नमः साधुज्ञाय नमः सुधामोत्थाय नमः सुविज्ञाय नमः सुलासिन्याय नमः विद्यारूपाय नमः ब्रह्मयाय नमः विशालाय नमः पद्मलोचनाय नमः सुखसदर ब्रह्मदाय नमः धर्मलोचनाय नमः धन्याय नमः स्वात्मिकाय नमः दयामूर्ताय नमः सुभद्राय नमः सहस्रस्वरूपिण्याय नमः सर्वदेवस्कृताय नमः सौम्याय नमः सहस्र नमस्कृताय नमः सत्यवेदन हंसलेव चामुण्डाय नमः कामिकाय नमः कालरात्राय नमः रहनाय नमः कलाधराय नमः नरसिंहाय नमः वरारोहाय नमः देवी नमः वाराह्यै नमः वारयासाय नमः कांताय नमः कामप्राय नमः विज्ञान रूपसभाय निराय नमः श्वेतानाय नमः कर्मज्ञान दिव्याय नमः सर्वभूषिताय नमः निरञ्जनाय निलयनाय तिरुवद्रभद्राय नित्रासन साम्राज्यम ब्रह्मा विष्णु शिवात्मय नमः हंसासाय नमः विज्ञान मंत्र विज्ञान
सरस्वत्यं महासरस्वत्यं विद्यायम ज्ञानाय कर्पूराय नमः सरस्वती देवी देवताभ्यो नमः नानाविध धर्मपत्र अक्षरपूजां समर्पयामि नानाविध धर्मपत्र पुष्पपूजां च समर्पयामि धूपमाघ्रापयामि वक्षश दीपं दर्शयामि धूपदीपां शुद्ध आचमनीं समर्पयामि नैवेद्यं भूर्भवश्रमः तस्वैन्यं वद्वदेवस्य धीमहि धियो योनयात् प्रचण्डत्वं बहिञ्चान् अमृतमस्तु नमो कैसायुञ्चन् वं प्राणैश्वर्यं ऐश्वर्यः समानैश्वर्य ब्रह्मणैश्वर्यः मध्ये मध्ये वान्मप्यामि स्तवक्षामि पादोक्षामि बुद्धादिमप्यामि निराजनं श्रेयकान्ताय कल्याणभेदभेदना श्रीवेङ्कटनिवासाय श्रीनिवासाय मङ्गलम् मङ्गलं गौतमेन्द्राय महीयमात्मने चक्रवर्तिनमोज्ञाय सर्वभौमाय मङ्गलं वीरवीरान्तवेद्याय मेघश्याममूर्तये पुंसां मोहनरूपाय पुण्यश्लोकाय मङ्गलं सकलविधाभ्यां नीरान्दश्यामि नीराजनं समर्पयामि कलगुणहरं पार्वतीपदे हर महादेव हर श्रीमन्त्रमारमण गोविन्दो हरि नमः पुष्पमा धारावस्ताज्यमनाय हाराय चक्रप्रविक्रान्तयस्य तमेव मित्रान् अमृतदेवोदयनाय पनयाय विजयशास्त्रेषं देवं विश्वासमिश्रभा विश्वं नारायण देवश्रं परमपदं विश्वप्रमाणं विश्वं नारायण महे विश्वमेवेदं पुरुषत्वमेवेदं विश्वशास्त्रेषं शास्त्रमचिना नारायण महात्मेयं विश्वात्मानन्दरायण नारायण प्रभज्योतिरात्माय प्रः नारायण परब्रह्म नारायण प्रः नारायण प्रभज्योतिरात्माय नारायण प्रः
इच्छिंचके सर्वं दृश्यते स्वेत्कलान्तर्वेश सर्वं व्याप्य नारायणः अनन्तमो योगविजयनोपेन विश्वब्रह्म पद्मयोगया सर्वैया भौत्यमका आलमश्वरस्यान्तेनाभ्यां पुरस्वैज्वालमालाभ्यं भागस्ते आत्मादो तन्दयं जलाविष्णुमच्चरस्य मद शान्तेशं दुष्मन्दसर्वं वेष्टा तस्मिन् स्नेहितं च स्थापितलेखवास्पदा निवासतमेकदावासत्रुमानस्याधिकामित्य परमात्मायोस्तः सा ब्रह्मस्य वैष्णवोष्णोस्नात्पायानि राजयन्दाहिने नमो वै वै श्रवणाय ब्रह्मसमे कामाय मिहं काम ईश्वरं वेदावि श्रवणाय महाराजाय नमः फलावेदपुष्पनिर्यं कृष्णमुख्यामि ज्ञानिकानि भावानि निर्माणकर्णाख्या शान्तानि गुणशक्तिवैष्णवदेवदे आवोहं भावात्मां भाक्रमाविम्बा अन्यराशरणं नास्तितमेव शरणं मम तस्मात् कारुण्यभावे पश्यश्वमहेश्वरी पश्यश्वपरमेश्वरी पश्यश्वरीश्वरी विरात्मनमस्कारं प्यामि पुनः पूजां करिष्ये रत्नमाचार्यामि श्यामनाम्बीयामि छन्दस्यामि गीतं श्रावयामि अश्वयामारोहयामि गयामारोहयामि सिंहगामारोहयामि कमामारोहयामि सरस्वतीदेव्याय नमः सकलव्या राजन्या भक्तव्या सत्कव्या पूज्यां समर्पयामि मंत्रहीनं क्रियाहीनं भक्तिहीनं द्रव्यहीनं जगदीश्वरी परमेश्वरी सरस्वती देवी देवता यत्पूजितो मया देवा परिपूर्ण तदस्तुते अनया ज्ञान आवाहन षोडश उपचार पूजया च समर्पयामि भगवान् सर्वात्मको सुप्रीतो सुप्रसन्नो वरदो भूत्वा तरे शुभकर्मण्यः एतत्फलितं सरस्वती देवी देवता पादार वृन्दार्पणमस्तु। ఒకసారి ఎంఎస్సీ ఇక్కడ కూర్చోడమ్మా మ్యాథ్స్ క్లాస్ జరిగింది కామన్గా ఓకేనా ఆ తర్వాత దాన్ని పెట్టి మనం స్టాప్
దండం పెట్టుకుంటానంటే వచ్చి దండం పెట్టుకోండి. ఎవరైనా దండం పెట్టుకుంటానంటే ఈ దండం పెట్టుకొని కూర్చోండి. Exponent means power. Exponent of in 5 factorial is 3. Exponent of 3 in 5 factorial is 1. Exponent of 5 in 5 factorial is also 1. Take another number. 1 factor. So, what is exponent of 2? 2 square and 2 into 3. 1 more. Exponent of 6. Exponent of 5. Exponent of 7. Right? Is it possible to find exponent of 2, 3, 5, etc. in 100 factorial? 100 factorial means 1 into 2 into 3 into 4 into and so on. ఈ మెథడ్ పాసిబుల్ అవుతుందా? హిందీ కావాలి బోర్డ్ అయిపోయింది నేషనల్ వెరీ ఫార్ములా కాన్సెప్ట్ exponent of prime number in n factor. Exponent of whole prime number in n factorial is defined as step of n by p plus step of n by p square plus step of n by p cube plus up to getting 0. So you know the meaning of step of something. What is step of 2.6? Step of 3.1? Step of 5? See example. Exponent of 2 in 100 factorial. By using this formula, exponent of prime number 2 in 100 factorial. What is n is 100, p is 2. Step of 100 by 2 plus plus 100 by 60 plus 100 by 30. Step plus 100 by 28. Clear what is the value of this one? 0. Because this is 0.something. Step of 0.something. 0. Next all values is 0. So 100 by 2. 50. Multiply. 100 by 8 means 12 point something. Step of 12 point something. 6.
6 point something. 3 point something.